कथायाः नाम मरुभूम्यां गंगावतरणम्। कच्छप्रदेशः खलु मरुभूमिः इव, तत्रस्थः भूजलस्तरः प्रतिदिनं निम्नतरं गच्छति। सागरस्य आक्रमणम् अपि प्रतिदिनं वर्धिष्णु वर्तते। अतः वर्षांतरेण एषा भूमिः पूर्णतः मरुभूमिः भवेत् इति वैज्ञानिकानां भयसूचना अस्ति। कः उपायः एतत् अवरोद्धुम्? ततः प्रविशति रामजीभाई मंजीभाई नाम कश्चित् सामान्यः कृषिवलः। प्रवहतः पर्जन्यजलस्य उपयोगः कथं कर्तव्यः एतस्मिन् विषये सः चिन्तितवान्। तज्जलं स्वकूपदिशामार्गस्थं कृत्वा कूपं जलपूरितं कर्तुं सः प्रयत्नशीलो भवत्। कौशल्यसर्वस्वानुभवौ तेन उपयोजितौ। किमेतेन मूर्खत्वेन इति वदन्ति ग्रामजनाः, किन्तु तान् उपेक्ष्य अदम्यसाहसेन तेन प्रयोगः प्रचालितः। जलप्रवाहेण सह पङ्कस्य तथा च पाषाणखण्डादीनाम् अवाञ्छितानां वस्तूनां कूपवेशमवरोद्धुं कूपात् नातिदूरं षट्फुटमितमेकं गंभीरं विवरं तेन खातम्। तस्योपरीतः प्रवहत् स्वच्छं जलं कूपे प्रवेशितवान्। फलस्वरूपेण ग्रीष्मकालेपि तस्यैव कूपः जलपूरितः दृष्टः, अन्ये तु शुष्काः इति अहो आश्चर्यम्। इदानीं सत्यं वातुलोयमिति वदन्तः जनाः तस्य कल्पना प्रयत्ननिष्ठादीन् गुणान् स्तुवन्ति स्म। तस्य प्रयोगव्ययोऽपि अत्यल्पः, केवलं 1000 रूप्यकाणि। मंजीभाई खलु उदारदीः, स्वप्रयोगस्य लाभमन्येभ्यः दातुं प्रयतते। सौराष्ट्रलोकमञ्चः नाम संस्था तेन स्थापितास्ति, तद्वारा सः अन्येषां मार्गदर्शनं करोति। तेन 3 लक्षमिताः कूपाः पुनर्जीविताः सन्ति। इतोपि आश्चर्यं यत् शासनस्य साहाय्यं विना तेन एतत् कार्यं कृतम्। अन्यराज्येषु एतत् प्रचारयितुं सः प्रयत्नशीलः। नाश्चर्यं यत् न केवलं भारतीयाः अपि तु विदेशीयाः तस्य कार्येण प्रभाविताः। धन्यः सः कृषिवलः, धन्या च तस्य कार्यनिष्ठा।